पार्वती महादेव जय गर्पकविनायकं भजे महागणपतेः वल्लीदेवसेनास्कान्धस्मरणं जय जय सुब्रह्मण्योऽहं सुत्सवेशा शिवसितम्भरमूढवस्य भगां जय जगदम्बिके தென்னாட்டுடைய சிவனே போற்றி எந்நாட்டவர்க்கும் இறைவா போற்றி போற்றி ஓம் ஹிருத்யாஸ்மஹம் ஜேரணமசோ பசத்யா மித்ரன் தேவம் மித்ரதேஜன்னோஸ்து அனுராதான ஹவிஷா வர்த்தயந்தः சதஞ்சீவம் சரதஸ்ஸ வீராः சர்வேஷாம் தேவி பிரசாதேன தீர்காயுஷ்யமஸ்து. Namaskaram. Welcome to Sahasrara Divine Rituals. Today we are going to perform the Navratri 2025 special Day 9 Goddess Chandika Parameshwari Trishati Puja. We are going to start with Lord Ganesha Puja, then Puja Sankalpa, and finally Chandika Parameshwari Trishati Puja. Now our group will start with Lord Ganesha Puja. Om Shri Mahaganapataye Namaha. Abrahmanda Bibilikantadanavritsudhram Bhavada Sputam Jakrat Swapna Sushupti Bhasagataja Sarvatra Jadim Yati Sadhevi Jagadambika Bhagavati Shri Rajarajeshwari Shri Vidya Garudanditi Subhagari Bhujat Sata Shrejase Rajarajeshwari Prabhatarigaji Namo Namaha. Suklam Bharadram Vishnum Shivaranam Chaturbhujam Prasannavadaram Dhyajet Sarvagrahopashattaje Vombuho. ओम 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 भूर्भुवस्वरम ममो भात समस्ते दुर्दक्षगद्वारा श्री परमेश्वर प्रीत्यर्थम तदेव लग्नं सुधिरं तदेवाधारा बलं चंद्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते वाणीपते ते गौरीपते शंकरीकं स्मरामि गरिष्यमाणस्य कर्मणः आरंभात् पूर्तिकालपर्यन्तं निर्विघ्नेन परिसमाप्त्यर्थम् आदौ विघ्नेश्वर पूजां करिष्ये अक्षतानुत्तरतो निरस्य अभवुभस्पृश्य ओम गंगे चैवने चैव गोदावरी सरस्वती सिंधु कावेरी जलेस्मिन् सन्निधिं गुरु दज्जलैः गणपतिबिम्बं प्रोक्ष्य ओं गजाननं चन्द्रसमानवर्णं स्वधन्तपाशाङ्कुशलड्डुकानि हस्तैर्तदानं कमलासनस्थं विघ्नेश्वरं नौमि सदा प्रसन्नौ ओं गणानाहं त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिश्चैदसादरम् ओम श्रीं ह्रीं गिलीं गिलौं गं गणपतये वरो सर्वजनं समानय स्वाहा. अस्मिन् बिम्बे सिद्धलक्ष्मीर्लवासमेत महागणपतिं ध्यायामि महागणपतिम् आवाहयामि महागणपतये नमासनार्थमक्षतान् समर्पयामि महागणपतये नमापादयोपाद्यं समर्पयामि महागणपतये नमस्तयो अर्घ्यं समर्पयामि महागणपतये मुखे आचमनीयं समर्पयामि महागणपतये नमः मधुपर्गं समर्पयामि महागणपतये नमः भूर्भुवस्सुवः शुद्धोदक स्नानं समर्पयामि स्नानानन्तरमाचमनीयं समर्पयामि महागणपतये नमः वस्त्र यज्ञोपवीत उत्तरीय आभरणार्थे अक्षतान् समर्पयामि महागणपतये नमः दिव्यपरिमलगन्धान् धारयामि महागणपतये नमः गन्धस्योपरि अलङ्करणार्थं हरिद्रा कुङ्कुमं समर्पयामि महागणपतये नमः मङ्गलाक्षतान् समर्पयामि महागणपतये नमः पुष्पमालां समर्पयामि महागणपतये नमः पुष्पैः सम्पूजयामि. ओं सुमुखाय नमः ओं एकदन्ताय नमः ओं कपिलाय नमः ओं गजकर्णकाय नमः ओं लम्बोदराय नमः ओं विकटाय नमः ओं विघ्नराजाय नमः ओं विनायकाय नमः ओं धूमकेतवे नमः ओं गणाध्यक्षाय नमः ओं बालचन्द्राय नमः ओं गजाननाय नमः ओं वक्रतुण्डाय नमः ओं शूर्पकर्णाय नमः ओं हेरम्भाय नमः ओं स्कन्धपूर्वजाय नमः वरसिद्धिविनायकस्वामिने नमो नमः. नानाविधपरिमलपत्रपुष्पाणि समर्पयामि धूपदीपनैवेद्यादिनाराध्य ओं दशाङ्कं कुङ्कुलं धूपं सुगन्धं च सुमनोहरम् आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां महागणपतये नमः. धूमाग्रापयामि धूपानन्तरमाचमनीयं समर्पयामि साध्यं त्रिवर्तिसंयुक्तं वह्निना योजितं मजाग्रहाणमङ्गलं दीपं त्रैलोक्यनिरापम् महागणपतये नमः. प्रत्यक्षदीपं दर्शयामि दीपानन्तरमाचमनीयं समर्पयामि भूर्भुवस्सुवः बलेन बलितं सर्वं त्रैलोक्यं चराचरं बलस्यास्य प्रदानेन सबलाश्च मनोरथाः. महागणपतये नमः. प्रथमात्मने नमः द्वितीयात्मने नमः तृतीयात्मने नमः तुरीयात्मने नमः पञ्चमात्मने नमः षष्ठात्मने नमः. महागणपतये नमः.
कदलीफलं नवेदजामि अनन्तरमाचमनीयं समर्पयामि भूर्भुवस्सुवः भूकीवरसमायुक्तं नागवल्लितलैर्घृतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यतां महागणपतयेर्महाकर्पूरताम्बूलं नवेदजामि अनन्तरमाचमनीयं समर्पयामि अथ कर्पूरज्योतिः ओम आदिपूज्यादिदेवाय दन्तमोदकधारिणे वल्लभा प्राणकान्ताय श्रीगणेशाय मङ्गलम् महागणपतये महाकर्पूरनीराजनं सुन्दरसजामि अनन्तरम् आचमनीयं समर्पयामि दिव्यरक्षां धारयामि ओं हर Please take the Ganapati Puja Karpura Arati. योपां पुष्पं वेदा पुष्पवान् व्रजावाहन् वसुमान् भवति चन्द्रमा अवाभां पुष्पं पुष्पवान् व्रजावाहन् वसुमान् भवति एवं वेधा योपामाजितरं वेधा आजितनवान् भवति महागणपतयेर्महावेदोक्तं दुर्पाञ्जलिं समर्पयामि गणपतिं प्रार्थ्य सदा बालरूपापि विघ्नात्रिहन्त्री महादन्तिवक्त्रापि पञ्चास्य मान्या विधीन्द्रादिभृत्या गणेशा पिता मे विदत्तां शिखं काभिकल्याणमूर्तिः वक्रतुण्डमहाकाया सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देवा सर्वकारजेषु सर्वदा महागणपतये नमो नमः अनन्तकोटिमनसाभीष्टप्रार्थनाप्रदक्षिणनमस्कारपुष्पाञ्जलिं समर्पयामि छत्रसाम्राज्यमस्तोपचारार्थे अक्षतान् समर्पयामि अनजा पूजजा श्रीमहागणपतिः प्रीयताम् पुनरक्षतानादाय कुट्टनं कृत्वा शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ ॐ ॐ अमृतं ब्रह्मा भूर्भुवस्वरोम् अमोभात्तसमस्तयदुदक्षगद्वारा श्रीपरमेश्वरप्रीत्यर्थं विघ्नेश्वरप्रार्थनवन्दनपूर्वकं शुभाभ्यां शुभेदिने शोभने मुहूर्त्याद्य ब्रह्मणः तृतीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यवहारिके प्रभवादिषष्टिसंवत्सराणां मध्ये स्वस्तिश्रीमङ्गलकरविश्वावसुनाम संवत्सरे दक्षिणाजने वर्षर्तौ कन्यामासे शुक्लपक्षे मङ्गलनवम्यां शुभतिथौ वासरः वासरस्तु अद्य भौमवासरयुक्तायां पूर्वाषाढनक्षत्रसंयुक्तायां शुभयोग शुभकरण एवं गुणसद्गुणसकलविशेषेण चट्टाजामस्यां वर्तमानाजां नवम्यां शुभदितौ ममोभात्तसमस्ते दुर्दक्षगद्वारा श्रीपरमेश्वरप्रीत्यर्थं Now we are going to perform the Puja Sankalpa for devotees. Karpagavalli and family. Kritika Nachatram Rishabharasi Karpagavalli. Sadabisha Nachatram Kumbharasi Sukumar. अस्य यजमानस्य सह कुटुम्बस्य अववर्णी नक्षत्रे मेषरासु जातं लोकेश नामधेयं शतपर्ण नक्षत्रे कुम्भरासु जातं सुजन नामधेयं जन्म नक्षत्रे जन्मरासु जातं नाम नक्षत्रे नामरासु जातं सहस्रारा डिवैन रिचुअल्स नाम्ना अलंकृतस्य यज्ञशालायां सर्वेषां यजमानकर्तॄणाम् आचार्यकर्तॄणां सर्वेषां भक्तमहाजनानां सहकुटुम्बानां क्षेमस्थैर्य धैर्य शौर्य वीर्य विजय भज भाग्याजुहारोग्य आनंद ऐश्वर्यानाम अभिवृद्ध्यर्थम रोग दटकात्रदा सिद्ध्यर्थम इष्टदेवता कुलदेवता प्रसाद सिद्ध्यर्थम अस्मिन् आलयस्य विराजमान सिद्धलक्ष्मीर्लभा समेत महागणपतेः श्रीविद्या पाञ्चाकल्पलता महागणपतेः श्रीवल्ली देवसेना समेत शिवसुब्रह्मण्य श्रीमद्बालात्रिपुरसुन्दर्यम्बिका सौभाग्य महावाराह्यम्बिका क्षेत्रवाल वटकनाथ भैरवस्वामिनः नन्दिकेश्वर आदित्य नवग्रहदेवताः इत्यादि परिवार देवता सहिताजी श्री सांब परमेश्वर जगदर श्रीविद्या ललिता महात्रिपुरसुन्दरी भुवनेश्वरी राजराजेश्वरी पराभट्टारिका परिपूर्ण कृपा कटाक्षुद्धर्तम सेडता शरण्नवरात्रि पुण्यकालाद्यदिन आराधित दुर्गा लक्ष्मी सरस्वती त्रिगुणात्मक स्वरूपधर मंगल चंडिका परमेश्वरी अंबा परिपूर्ण कृपा कटाक्षुद्धर्तम कृपा कटाक्ष प्रसादेन च इतः पूर्वं क्रियमाणानाम् इदानीं करिष्यमाणाम् इतः परं करिष्यमाणानां समस्त कार्येषु निर्विघ्नता सिद्ध्यर्थं कार्येषु सर्वदा सर्वदानुकूल वरप्रसाद सिद्ध्यर्थं समस्त कार्येषु मध्ये संभावित विघ्न चेतन पूर्वकं तामस दोष निवृत्ति पूर्वकं कार्येषु जगत्व प्राप्त सिद्ध्यर्थं सर्वेषां भक्तमहाजनानां चंडिका परमेश्वरी विशेष अनुग्रहेण च दुःस्वप्न दुस्सहुन दुर्गति दौर्मनस्य दुर्भिक्ष दुर्व्यसन दुस्सहे दुर्यसांसि उद्भादय ताभय विषभीतिमशत्रकार्तीं व्याधीं च नाशकदमे जगदामदेश इत्यादि दुःखोभद्रवानां दारिद्र्य दुःखोभद्रवानां निवारणफलसिद्ध्यर्थं
समस्तमङ्गल अवाप्तिसिद्ध्यर्थं सर्वेषां भक्तमहाजनानां अंतर्दृष्टि बहिर्दृष्टि हितदृष्टि अहितदृष्टि नेत्रदृष्टि अनुकूलदृष्टि प्रतिकूलदृष्टि कुटुंबदृष्टि व्यापारदृष्टि बंधुजनदृष्टि वाग्दृष्टि परदृष्टि राजदृष्टि मित्रदृष्टि शत्रुदृष्टि दृष्टिदृष्टि इत्यादि समस्त रूपेण दृष्टिबाधा दृष्टि उपद्रवादीनां एतत्क्षणेन निवारणफलसिद्ध्यर्थं समस्त रूपेण मंगल अवाप्तिसिद्ध्यर्थं सर्वेषां भक्तमहाजनानाम् अंतःशत्रु बहिःशत्रु हितशत्रु अहितशत्रु नेत्रशत्रु अनुकूलशत्रु प्रतिकूलशत्रु कुटुंबशत्रु व्यापारशत्रु बंधुजनशत्रु वाक्शत्रु परशत्रु राजशत्रु मित्रशत्रु शत्रुशत्रु शरीरशत्रु शारीरशत्रु मनोवंचकशत्रुवादि समस्त रूपेण शत्रुबाधा एतत्क्षणेन निवारणफलसिद्ध्यर्थं चतुर्प्रयुक्त वस्याकर्षणमोहनस्तंभन मारणोच्चाटन बन्धनभेदन इत्यादि अट्टकर्म प्रयोगादि शत्रु उपद्रवानाम् एतत्क्षणेन निवारणफलसिद्ध्यर्थं परमंत्र परतंत्र परयंत्र परविद्यानां चेतनार्थम् आत्मवंत्र आत्मतंत्र आत्मयंत्र आत्मभूजानां फलितप्राप्तिसिद्ध्यर्थं तत्फलितेन भक्तजनस्य वशं स्वीकरणप्राप्तिसिद्ध्यर्थं सर्वेषाम् अप्राप्तलक्ष्मीनिवारणार्थं प्राप्तलक्ष्मी धर्ममार्गेण चिरकालसंरक्षणप्राप्तिसिद्ध्यर्थं नवनिधिसहितस्य धनकनकवस्तुवाहनधेनुहिरण्यभुवनभोक्त्यकण्ठसाम्राज्यविच्छिन्नहन्तति शत्रुपराजक सदभीष्टलक्ष्मीकटाक्षप्राप्त्यर्थं लक्ष्मीस्थिरधरप्राप्तिसिद्ध्यर्थं सर्वेषां कुबेराजिव ऐश्वर्यकटाक्षवाप्तिसिद्ध्यर्थं समस्तरूपेण मङ्गलावाप्तिसिद्ध्यर्थं सर्वेषां विद्यार्थीनां धर्ममार्गेण सकलविद्यापारङ्गत्वसिद्ध्यर्थम् अक्षरलक्षणलिखितमूलपरीक्षायां प्रथमश्रेण्य उन्नतोन्नतप्राप्तिसिद्ध्यर्थं गङ्गाप्रवाहिन वाक्विलास वाक्सादुर्यप्राप्त्यर्थं मधिमेधा प्रज्ञासिद्धिः अभिवृद्धिप्राप्तिसिद्ध्यर्थं श्री चंडिका परमेश्वर विशेष अनुग्रहेण च क्षणे क्षणे विद्यालाभ अभिवृद्धिप्राप्त्यर्थं सर्वेषां भक्तमहाजनानां शरीरे पादादिनखशकपर्यन्तं शिरसादिपादपर्यन्तं मध्ये सम्भूत सम्भावित सम्भविष्यमाण उष्णज्वर पित्तज्वर वातज्वर श्लेष्मज्वर आलापज्वर सन्निपातज्वर कृत्रिमज्वर कृत्रियादिकज्वर माहेन्द्रज्वर दिनज्वर सन्ध्याज्वर रात्रिज्वर वारज्वर मासज्वर षाण्मासज्वर पक्षज्वर संवत्सरज्वरादि सर्वांगज्वर रोगोपद्रवानाम् एतत्क्षणेन निवारणफलसिद्ध्यर्थं सर्वेषां पीनसश्वासकाशज्ञादि रोगबाधा निवारणफलसिद्ध्यर्थं शीतवैत्यकबाधादि रोगबाधा निवारणफलसिद्ध्यर्थं समस्त उन्मत्तदोषादीनां निवारणार्थं समस्तरूपेण उष्णतापरोगाणां निवारणार्थं शिरःशूल अङ्गशूल नेत्रशूल कटिशूल पार्श्वशूलादिशूलरोगाणां शूलकुल्मादिरोगाणां निवारणफलसिद्ध्यर्थं समस्तरूपेण क्रूर विचित्र रोग व्याधि उपद्रवानां निवृत्तिपूर्वकं मणिमंत्र औषध प्राप्ति सिद्धिद्वारा वैद्यचिकित्सायां सामर्थ्यफलसिद्ध्यर्थं सर्वेषां वेदोक्तं सदायुः संपूर्णता प्राप्ति सिद्ध्यर्थं शुभङ्करीणां सौलभ्य सौशील्य सौश्रिय सौमुख्य दीर्घ सौमङ्गल्यवाप्ति सिद्ध्यर्थं सर्वेषां भक्तमहाजनानां सकलविधकष्टनष्टादीनाम् आपद्विपत् इत्यादि उपद्रवानां निवृत्तिपूर्वकं भविष्यत्काले सदा संतोषकर सकल सौभाग्यकर सकल संपत्कर सकल श्रेयस्कर प्राप्ति सिद्धिद्वारा शरण्नवरात्रि पुण्यकाल नवदिन सायंतनीय विशेषता श्री दुर्गा लक्ष्मी सरस्वती त्रिगुणात्मक स्वरूपत्रमंगल चंडिका परमेश्वरी यथाशक्ति ध्यानावाहनादि षोडशोपचार पूजा पुरस्सर मूलमंत्र दर्शति रामार्चनं करिष्ये धेन परमेश्वरं प्रीणजानि अक्षदानुत्रतो निरस्य अभवुपस्पृश्य ओं गणानाहं त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आरशृण्वन्नोदविश्रीदशाधनम् अस्माद्बिम्बात् महागणपतिं यदाशुकमिदास्थानमधिष्ठा भजामि शोभनार्थे क्षेमाय पुनरागमनाय च ओं क्षत्रस्य राजा वरुणोति राजः नक्षत्राणागुं शतभिषक्वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायुः वल्लभ महागणपति प्रसाद बल सिद्धिरस्तु. Please take the Ganapati Puja Prasada. अदे प्रधान पूजा प्रारंभः. ओं बम भद्रकाली नमः बम भैरवाज नमः लं लंबोदराज नमः. अस्य श्री आश्रमास्तीर्ज सौहृदित्वासवारम् अभिमन्त्रज आसनं प्रोक्ष्य अस्य श्री आसनमहामन्त्रस्य पृथिव्या मेरुपृष्ठऋषि सुतरं चन्तः कूर्मो देवता आसने विनियोगः पृथिवी त्वजा धृता लोका देवी त्वमुष्णा धृता त्वं सुधारयवां देवी पवित्रं गुरुशासनम् अनन्तासनाय नमः वीरासनाय नमः शरासनाय नमः योगासनाय नमः आधारशक्तिकमलासनाय नमः इति शुकासने उपविश्य
ओम अपसर्पन्तु देहभूता जयभूता भुवि संस्थिता देहभूता विघ्नकर्तारः देनच्छन्तु शिवाग्नजा उग्रभूतपिशाचाश्च ये च वै भूमितारका जयदेषाम् अविरोधेन ब्रह्मकर्म समारभे ओम ओम नमः इति शिखां पद्याम् अवौ वस्पृश्य ओम अग्निं धूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् ओम राम ह्रीं रूं रैं रौं रः रमरवरजुम् अग्निमण्डलाजर्मः धूम्रार्चितसकरादिभ्यो नमः ओम आसत्येन सावर्धमानोन् वेसकेन मृतं मृत्यञ्च हिरण्येन सविता रथेना देवोजादिभुवना विपश्यन्ने ओम हां ह्रीं हूं हैं हौं हः हमलवरजुम् आदित्यमण्डलाजर्मः ओम तपिन्याद्वासकरादिभ्यो नमः ओम आभ्याजस्व समेदुते विश्वदस्वमवृष्णिजं बभावाजस्य शङ्कते ओम सां सीं सौं सैं सौं सः समलवरजुं सोमण्डलाजर्मः अमृतादिषोडशकलादिभ्यो नमः तन्मध्ये कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रितः मूले तत्रस्थो ब्रह्मा मध्ये मातृगणास्पदाः कुक्षौ सागरा सर्वे सप्तद्वीपा सुन्दरा ऋग्वेदो यजुर्वेदो सामवेदो पितर्पणः अंगैश्च सहिता सर्वे कलशाम्बसमाश्रिताः आजान्तु देवपूजार्थं दुरितक्षयकारकां गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु स्वदा देव्यै च विद्महे सर्वसिद्धियै च धीमहि तन्नः स्तुतिप्रचोदयात् स्वदा देव्यै च विद्महे सर्वसिद्धियै च धीमहि तन्नः स्तुतिप्रचोदयात् स्वदा देव्यै च विद्महे सर्वसिद्धियै च धीमहि तन्नः स्तुतिप्रचोदयात् स्वदा देव्यै च विद्महे सर्वसिद्धियै च धीमहि तन्नः स्तुतिप्रचोदयात् स्वदा देव्यै च विद्महे सर्वसिद्धियै च धीमहि तन्नः स्तुतिप्रचोदयात् स्वदा देव्यै च विद्महे सर्वसिद्धियै च धीमहि तन्नः स्तुतिप्रचोदयात् स्वदा देव्यै च विद्महे सर्वसिद्धियै च धीमहि तन्नः स्तुतिप्रचोदयात् स्वदा देव्यै च विद्महे सर्वसिद्धियै च धीमहि तन्नः स्तुतिप्रचोदयात् कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी महानद्या पञ्चगङ्गा प्रकीर्तिताः तीर्थपात्रे वरुणादिनो सकलाराधनैस्वर्चितं दज्जलैः देवीबिम्बं पूजामण्डपं देवताबिम्बं च प्रोक्ष्य पूजाद्रव्याणि च प्रोक्ष्य स्वात्मानं प्रोक्ष्य सर्वं शुचिः ओम हेकण्ठे सुस्वरे पीठे गण्डात्मनिभूषिते वादयन्तिपराडन्ते गण्डादेवं प्रपूजयेत् सर्ववाद्योत्तमे कण्ठे देवानां वल्लभे शुभे देवीपूजनकारोजं त्वां तु सम्पूजयाम्यहं गण्डोपरिस्थितवृषभे वृषभाजर्मः वृषभस्य सुरवन्देशे रुद्राजर्मः कलान्देशे विष्णवेर्मः जान्वन्देशे ब्रह्मणेर्मः दण्डे शिवाजर्मः नाळे ब्रह्मेन्द्र देवताभ्यो नमोट्टे वायुदेवाय सरस्वती सरस्वतीर्मः सुषिरे सोमदेवाजर्मः घण्टा देवताभ्यो नमः समस्तोपचारान् समर्पयामि आगमार्थं तत्र देवताह्वानलाञ्छनम् इति घण्टां सन्ताट्याम् ओम सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते ऐश्वर्यमाधुरारोग्यं मङ्गलं देहि मे शुभे दीपदेव्यै नमः दीपमहालक्ष्म्यै नमः प्रार्थनापूर्वकनमस्कारान् समर्पयामि ओम देहो देवालय प्रोक्तो जीवो देवसनातनः त्यजेदज्ञानमाल्यं सोऽहं भावेन पूजयेत् ओम आत्मा मे शुद्ध्यन्तां ज्योतिरहं विरजामि भाप्मा भुजासुग्स्वाहा अंतरात्मा मे शुद्ध्यन्तां ज्योतिरहं विरजामि भाप्मा भुजासुग्स्वाहा परमात्मा मे शुद्ध्यन्तां ज्योतिरहं विरजामि भाप्मा भुजासुग्स्वाहा हंस हंसाय विद्महे परमहंसाय धीमहि हंस प्रचोदयात् हंस हंसाय विद्महे परमहंसाय धीमहि हंस प्रचोदयात् हंस हंसाय विद्महे परमहंसाय धीमहि हंस प्रचोदयात् आमात्मने नमः मन्दरात्मने नमः परमात्मने नमः ज्ञानात्मने नमः आत्मदेवताभ्यो नमः समस्तोपचारान् समर्पयामि ओम आब्रह्मलोकादाशेषात् आलोकालोकपर्वता देवसन्धि द्विजा देवास्तेभ्यो नित्यं नमाम्यहम् ओं नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो सर्षिभ्यो महद्भ्यो नमो गुरुभ्यः सर्वोपप्लवरहितप्रज्ञानगणः प्रत्यगर्तो ब्रह्माहमस्मि सोऽहमस्मि ब्रह्मैवाहमस्मि ओम श्रीनाथादिगुरुत्रयं गणपतिं पीडत्रयं भैरवं सिद्धौ कुम्भटगत्रयं पदयुगं दूतीक्रमं मण्डलं वीरान्द्युष्टषष्टिनवकं वीरावलीपञ्चकं श्रीमन्मारणिमन्त्रासहितं वन्दे गुरोर्मण्डलम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः चराचरमिदं सर्वं जगत्स्थावरजङ्गमं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः सच्चिन्मयं सदापूर्णं सच्चिदानन्दमद्भुजम् असिपदं दर्शितं येन तस्मै श्रीगुरवे नमः गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः वन्दे गुरुपदद्वन्द्वपाङ्मनसगोचरं रक्तशुक्लप्रभामिश्रमदर्क्यं त्रिब्रह्मः
नारायणं भक्तों वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रपदास्य शिष्यं श्रीशङ्कराचार्यं च हस्तामलकं च पद्मपादं च शिष्यं तं त्रोटकं वार्तिककारपं ज्ञानस्मद्गुरून् सन्ततमानतोऽस्मि सहस्रदलपङ्कजे सकलसीतरश्मिप्रभुं वराभुजकराम्बुजं विमलगन्धपुष्पाम्बरं प्रसन्नवदने क्षणं सकलदेवतारूपिणं स्मरेत् शिरसि हंसकं तदपितारपूर्वं गुरुम् नित्यानन्दं परमसुगतं हेवतं न्यारमूर्तिं विश्वाधीतं गगनसरसं तत्त्वमस्यादिलक्ष्यं एकं नित्यं विपरमचरं सर्वदी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि शिवाचार्यपर्यन्तां शङ्कराचार्यमध्यमास्पदाचार्यपर्यन्तां वन्दे गुरुपरम्परां श्रीगुरुपरमगुरुपरमेष्टिगुरुचरणारविन्दाभ्यां नमः। ओम सामान्यर्कजरेण भूर्भुवस्वराभवं सम्प्रोक्ष्य ओम श्रीं ह्रीं क्लीं महामण्डूकादिर्मः कालाग्निरुद्रादिर्मः मूलप्रकृतिर्मातारशक्तिर्मः आदिगोर्मादिर्मः अनन्तादिर्मः वराहादिर्मः मृदार्णवादिर्मः रत्नद्वीपादिर्मः हेमकरजैर्मः मणिपूतलादिर्मः रत्नमण्डपादिर्मः स्वर्णवेदिकाजिर्मणवत्नसिंहासनादिर्मः धर्मादिर्मः ज्ञानादिर्मः वैराग्यादिर्मः ऐश्वर्यादिर्मः अधर्मादिर्मः ज्ञानादिर्मः वैराग्यादिर्मः ऐश्वर्यादिर्मः सत्त्वादिर्मः रसेर्मः तपसेर्मः माजाजिर्मः विद्याजिर्मः पद्माजिर्मः अनन्तगन्धाजिर्मः संविन्नारायणः भगवतिमज भद्रेभ्यो नमः भगवतिमज केसरेभ्यो नमः पञ्चाशत्वर्णकर्णिकाजीर्मः अमर्गमण्डलायर्मः ओं सूर्यमण्डलायर्मः ओं सोमण्डलायर्मः आमात्पनेर्मः अम्मन्तरात्पनेर्मः ओं परमात्पनेर्मः ह्रीं ज्ञानात्पनेर्मः ज्ञानदत्त्वात्पनेर्मः मायादत्त्वात्पनेर्मः विद्यादत्त्वात्पनेर्मः ओं कलादत्त्वात्पनेर्मः परदत्त्वात्पनेर्मः श्री चंडिका परमेश्वरी संयोगयोगपद्मपीडासनाजर्मः ब्राह्मीर्मा माहेश्वरनीर्मा गौमारजीर्मा विष्णुजीर्मा वाराहीर्मा महेन्द्रजीर्मा चामुण्डाजीर्मः महालक्ष्म्यै नमः। धन्मध्ये देवीं ध्यायेत् ओं माधर्मेमतगैटभग्निमकषप्राणापहारोद्यमे हेलानिर्मितधूम्रलोचनपतेः चण्डमुण्डार्दिनि निःशेषीकृतरक्तबीजतनुजे नित्ये निशुम्भावहे शुम्भद्वं श्रीसंहरासुदुरितं दुर्गे नमस्ते अम्बिके। ओं श्री चंडिका परमेश्वरी अमृत चैतन्यमूर्तिं कल्पयामि नमः। ओं जातवेदसे सुनवाम सोममराधि यतोनितः तिवेतः शनपरिषदय दुर्गान् विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं चरणं अहं प्रपद्ये सुदर्शिधरसे नमः। हिरण्यवर्णां हरिणीं सुवर्णरजतश्वजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेतो महावः। प्रणो देवी सरस्वती वाजे बिर्वाजिनीवती धीरा पवित्रजवतु महादेव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नश्चण्डी प्रचोदयात्। ओं महापद्मनान्तस्ते कारणानन्तविग्रहे सर्वभूतहिते मातः ये ह्येहि परमेश्वरीं ये ह्येहि देवदेवेशि त्रिपुरदेवपूजिते परामृतप्रिये शीघ्रं सान्निध्यं गुरुसिद्धिते देवेशि भक्तसुलभे सर्वाभरणसंयुते यावत् त्वामुपदेक्ष्यामि तावत् त्वं सुस्थिरा भव। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे। अस्मिन् बिम्बे चण्डिका परमेश्वरीं ध्यायामि चण्डिका परमेश्वरीम् आवाहयामि। अस्य श्री प्राणप्रतिष्ठा महामन्त्रस्य ब्रह्मविष्णुमहेश्वरारजहारिकसामद्रबाणसिन्तांसि सकलजगत्सृष्टिस्थिति संहारकारिणि प्राणशक्तिपरा देवता आं बीजं ह्रीं शक्तिः क्रों कीलकं प्राणप्रतिष्ठार्थे जपे विनियोगः आमङ्गुष्ठाभ्य नमः ह्रीं दर्जनीभ्यां नमः क्रों मध्यमाभ्य नमः आमनामिकाभ्य नमः ह्रीं गट्टिकाभ्य नमः क्रों करतलगर्भुष्ठाभ्यां नमः आं हृदयाजिर्मा ह्रीं शिरसे स्वाहा क्रों शिखाजी विषडे आं कवचाजहुं ह्रीं नेत्रत्रयाजोषुडे क्रोमस्त्राजभट्भूर्भवश्रोमिदिग्बन्तः ध्यानं रक्ताम्भोधिस्तबोधोल्लसधरुणसरोजातिरूटाकराब्जैः वासं गोदण्डभिक्षुद्भवमणिपुणव्यङ्कुशं पञ्चपाडान् बिभ्राणाश्रीकपालादृलसितापीनवक्षोरुहाट्या देवी बालार्घवर्णा भवति सुखकरिः प्राणशक्तिपरा नः। आं ह्रीं क्रों ह्रीं आं यरलवशससहं हंसः सोऽहं सोऽहं हंसः आं यां रां लां वां सं शं संहं लमक्षम् अस्मिन् बिम्बे चण्डिका परमेश्वरी प्राणाः प्राणाः मूर्तवजिवः स्थितः सर्वेन्द्रियाणि वाङ्मनः तक्षुः श्रोत्रजिह्वाघ्राणवाक्पाणिपादबाजुवस्थानि प्राणो भानु ज्ञानोदानसमानाः यैवागत्य स्वस्ति सुखं चरन्तट्टन्तु स्वाहा सान्निध्यं कुरु स्वाहा।
आवाहितो भव स्थापितो भव सन्निहितो भव सन्निर्धो भव सम्मुखी भव अवकुण्ठिता भव सुप्रीता सुप्रसन्ना वरदा भव प्रसीद प्रसीद वन्धन धेनु योनि नमस्कारं मुद्रां प्रदस्य ओं भूः प्राणवदट्टा भजामि भुवः प्राणवदट्टा भजामि शुभः प्राणवदट्टा भजामि भूर्भुवस्वः प्राणान् प्रतिष्ठा भजामि जीवन प्रतिष्ठा भजामि प्राणप्रतिष्ठापनकाले प्राणशक्ति नमो नमः। अमृते अमृतोद्भवे अमृतेश्वरी अमृतवर्षिणि अमृतं प्राशय प्राशय स्वाहा अमृतं भवतु। चंडिका परमेश्वरी प्राणशक्ति नमः। बहुबीजबलं निवेदयामि अनन्तरम् आचमनीयं समर्पयामि। ओम आगच्छ आगच्छ देवदेवेशि तेजोराशिगत्पदे गृजमाणां मजापूजां गृहाण सुरसत्तमे। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे पुनरावाहयामि। ओम नानारत्नसमायुक्तं कार्तस्वरविभूषितम् आसनं देवदेवेश प्रीत्यर्थं प्रतिगृह्यताम्। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे नवरत्नखचितस्वर्णसिंहासनार्थं पुष्पाक्षतान् समर्पयामि। गङ्गादिसर्वतीर्थेभ्यः मया प्रार्थनया हृतं ध्वजमेतत्सुखस्पर्शं सौख्यार्थं प्रतिगृह्यताम्। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे पादयोः पाद्यं समर्पयामि। नमस्ते देवदेवेशी नमस्ते धरणीधरे नमस्ते कमलाकान्ते गृहाणार्घ्यं नमोऽस्तुते। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे स्तयोर्घ्यं समर्पयामि। कर्पूरवासितं दोजं मन्दाहिन्या समाहृतम् आचम्यतां जगन्मातः मया दत्तं हि भक्तितः। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे आचमनीयं समर्पयामि। ओम गंगा च यमुना चैव नर्मदा च सरस्वती कृष्णा च गौतमी वेणी क्षिप्रा सिन्धुष्वलीव च कावेरी वयोष्णदेवा च ताभ्यः स्नानार्थमाहृतं ध्वजमेतत्सुखस्पर्शं स्नानार्थं प्रतिगृह्यताम्। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरम् आचमनीयं समर्पयामि। सर्वभूषादिके सौम्ये लोकलज्जानिवारणे वाससी प्रतिगृह्यतान् मया तुभ्यं समर्पिताम्। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे सकञ्चुकवस्त्रं समर्पयामि। ओम नानारत्नसमायुक्तं मुक्तामणिभूषितं भूषणं देवदेवेशि प्रीत्यर्थं प्रतिगृह्यताम्। प्रथमभूषणमाङ्गल्यसूत्र रत्नमुकुटकटकहारकेयूरकरकङ्कणभूषणकडिसूत्रपादनूपुरादि नानाभरणार्थे पुष्पाणि समर्पयामि। ओम श्रीकण्ठशन्तरं दिव्यं गन्ताट्यं सुवनोहरं विलेभरं सुरश्रेष्ठे प्रीत्यर्थं प्रतिगृह्यताम्। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे दिव्यपरिमलगन्धान्धारयामि। लक्ष्मी वशीकरणचूर्णशकोधराणि त्वत्पादपङ्कजरजांसि शिवे जयन्ति पादप्रणामृणारणां ललाटे रुम्पन्ति दातृलिखितानि दुरक्षराणि। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे गन्धस्योपरि हरिद्रा कुङ्कुमं समर्पयामि। अक्षतांसु सुरश्रेष्ठकुङ्कुमाक्तांसु शोभितान् मया निवेदितान् भक्त्या गृहाण परमेश्वरी मङ्गलाक्षतान् समर्पयामि। पुष्पाणि सुगन्धीनि मालध्यातीनि च प्रभो मया हृतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे पुष्पमालां समर्पयामि। पुष्पैः सम्पूजयामि। ओम विद्युद्दामसमप्रभां मृगपतिस्कन्दस्थितां भीषणां कन्याभिकरवालकेडबलसस्तस्ताभिरासेवितां हस्तैश्चक्रगदाशिकेडविशिखां शापं कुडं दर्शनीं बिभ्राणामरणात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ओम महादेव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नश्चण्डी प्रचोदयात्। ओम ऐं कारपीठमध्यस्था जीर्भः। ओम ऐं कारासनसुस्थिता जीर्भः। ओम ऐं कारजपसन्तुष्टा जीर्भः। ओम ऐं कारजपसौख्यदा जीर्भः। ओम ऐं कारमोहनपरा जीर्भः। ओम ऐं कारवरणोज्ज्वला जीर्भः। ओम ऐं काररूपा जीर्भः। ओम ऐं कारजीर्भः। ओम ऐं कारवरवर्णिनीर्भः। ओम ऐं कारकल्पवृक्षस्था जीर्भः। ओम ऐं काराम्बुजलोचना जीर्भः। ओम ऐं कारवाच्या जीर्भः। ओम ऐं कारपूज्या जीर्भः। ओम ऐं कारपङ्कजा जीर्भः। ओम ऐं कारघरणवासा जीर्भः। ओम ऐं कारगिरिरूपिण्यीर्भः। ओम ऐं कारगन्धरासिंहीर्भः। ओम ऐं काराक्षशोभिता जीर्भः। ओम ऐं काराब्जसमासीना जीर्भः। ओम ऐं कारमुख्यमण्डला जीर्भः। ओम ऐं कारारण्यहरिण्यीर्भः। ओम ऐं कारामृतवर्षिण्यीर्भः। ओम ऐं कारकमलावासा जीर्भः। ओम ऐं कारोद्यानवासिन्दीर्भः। ओम ऐं कारवन्दितपता जीर्भः। ओम ऐं कारवरधाजिन्दीर्भः। ओम ऐं कारामृतसन्तात्तरजीर्भः। ओम ऐं कारामृतभाजिन्दीर्भः। ओम ऐं कारारण्यसञ्चारा जीर्भः। ओम ऐं काराश्रीविराजिता ओम ऐं कारमन्त्रसञ्चभ्या जीर्भः। ओम ऐं कारजपसिद्धिता जीर्भः। ओम ऐं कारनन्दनोद्यानकुसुमोज्ज्वलमूर्तजा जीर्भः। ओम ह्रीं कारमन्त्रसमवासा जीर्भः।
ओम ह्रीं कारमन्त्रसम्भासा जीर्वः ओम ह्रीं कारकुसुमशोभिता जीर्वः ओम ह्रीं काररूपा जीर्वां ह्रीं कार जीर्वां ह्रीं कारामुजमध्यका जीर्वां ह्रीं कारपूजनप्रीता जीर्वः ओम ह्रीं काराक्षरूपिण्यीर्वः ह्रीं काराक्षरसञ्जव्या जीर्वः ओम ह्रीं कारारण्यवल्लर्जीर्वां ह्रीं कारमणिभूषाट्या जीर्वां ह्रीं कारारामशोभिता जीर्वः ओम ह्रीं कारजपसुप्रीता जीर्वां ह्रीं कारकमलोज्ज्वला जीर्वां ह्रीं कारशिखिसम्रूढा जीर्वः ओम ह्रीं कारानन्दधाजिण्डीर्वः ह्रीं कारगिरिशम्भूता जीर्वां ह्रीं कारगिरिवासिनीर्वः ओम ह्रीं कारोद्यानपीठस्था जीर्वां ह्रीं कारवरदाजिण्डीर्वां ह्रीं काररञ्जनपरा जीर्वः ओम ह्रीं कारादर्शबिम्बिता जीर्वां ह्रीं कार उद्यानसंशोभा जीर्वः ओम ह्रीं कारारण्यवासिनीर्वां ह्रीं कारवलसद्रूपा जीर्वः ओम ह्रीं कारादित्यभास्वरा जीर्वां ह्रीं कारेन्दुकलाधर्जीर्वः ओम ह्रीं कारशशिमण्डला जीर्वां ह्रीं कारनाथरसिका जीर्वां ह्रीं कारास्वादभृङ्गिका जीर्वः ओम ह्रीं कारवापिका हंसीर्वां ह्रीं कारालापकोकिला जीर्वां ह्रीं कारोज्ज्वलसर्वाङ्कीर्वः ओम ह्रीं कारमदभत्ता जीर्वां क्लीं कारमदभत्ता जीर्वः क्लीं कारपद्मनजा जीर्वां क्लीं काररतिकस्थिता जीर्वां क्लीं कारबिम्बशंशोभा जीर्वः ओम क्लीं काराह्लादचन्द्रिका जीर्वां क्लीं कारानन्दसन्धातर्जीर्वां क्लीं कारमणिमण्डपा जीर्वः ओम क्लीं कारपीठमध्यस्था जीर्वां क्लीं कारपरसौख्यता जीर्वां क्लीं कारसौधमध्यस्था जीर्वः ओम क्लीं कारतिलकोज्ज्वला जीर्वां क्लीं कारामोदहृदया जीर्वां क्लीं कारवशिखप्रदा जीर्वः ओम क्लीं कारबीजसर्वस्वा जीर्वां क्लीं स्थिता जीर्वां क्लीं निवासिनीर्वा क्लीं कारसाधकपरा जीर्वः ओम क्लीं कारकलुषाभा जीर्वां क्लीं कारपुट्टिसन्धातर्जीर्वां क्लीं कारकमलासना जीर्वां क्लीं कारपद्मसम्भासा जीर्वः ओम क्लीं कारमधुभाजिण्डीर्वां क्लीं कारजावहस्ताट्या जीर्वां क्लीं कारेषु सुबाहुका जीर्वः ओम क्लीं कारकुसुममध्यस्था जीर्वां क्लीं कारकुसुमशोभिता जीर्वां क्लीं कारमधुरालापा जीर्वः ओम क्लीं काराङ्कुशशोभिता जीर्वां क्लीं कारपद्महस्ताट्या जीर्वां क्लीं कारमधुवापिका जीर्वः ओम क्लीं कारहतदैत्योका जीर्वां क्लीं कारोद्भलमालिका जीर्वां क्लीं कारानलसन्तक्तदुष्टदैत्यसमूहिका जीर्वः ओम क्लीं कारनन्दनोद्यानमणिमण्डपशोभिता जीर्वः ओम चापबाणलसतहस्ता जीर्वः ओम चारुचन्द्रकलाधरा जीर्वां चाम्बे कुसुमप्रीता जीर्वां चारुणोपरशोभिता जीर्वां चारुरूपा जीर्वः ओम चारुहासा जीर्वां चराचरनिवासिनी जीर्वां चातुर्वर्ण्यसमाराध्या जीर्वां चारुशुभ्रुसुशोभिता जीर्वः ओम चारुकुसुमाकार नासादण्डविराजिता जीर्वां चावरद्विगसंबीज्य लक्ष्मीवाणी सुशोभिता जीर्वः ओम चारुदन्धा जीर्वः ओम चारुजिह्वा जीर्वः ओम चारुकुण्डलशोभिता जीर्वां चारुदेहा जीर्वः ओम चारुगण्ठा जीर्वां चारुहस्ता जीर्वः ओम चतुर्भुजा जीर्वः ओम चारुपादा जीर्वां चारुजङ्घा जीर्वां चारुवक्षोजग्मा जीर्वः ओम चारुवक्षा जीर्वः ओम चारुनासा जीर्वां चारुजगनोज्ज्वला जीर्वां चारुवृष्टा जीर्वां चारुगट्टीर्वः चारुपार्श्वद्वयोज्ज्वला जीर्वां चारुनेत्रा जीर्वां चारुकर्णा जीर्वः ओम चारुनेत्रलाटिका जीर्वां चारुकेशीर्वां चारुमूर्तिर्वां चारुसर्वाङ्गसुन्दरीर्वः ओम मुंडसेना महाशंकरादविमोहिता जीर्वां मुंडसेना महावेगगर्जनस्तंभकारिणीर्वः ओम मुंडसेनापति शंकरजया शब्दविमोहिता जीर्वां मुंडसेनापतिव्रातव्यासंसमुत्सुका जीर्वः मुंडासुरसमूसंगकण्ठाजयकोशमूर्छिता जीर्वां मुंडासुरसमूकोशस्वशब्दविनिवारिणीर्वः मुंडजल्पोऽसोत्साह हतदैत्यसन्न्यसमुत्सुका जीर्वः मुंडासुरवधोद्युक्तकट्टहस्तसुशोभिता जीर्वां मुंडासुरभायुक्तसंस्तंभितभासुरा जीर्वः मुंडदूषितशक्तियोगदैत्यसङ्गविधारिता जीर्वां मुंडकोपप्रज्वलितवेददेवसमुत्सुका जीर्वः मुंडासुरभायुक्तदेववाद्यसुकोषिता जीर्वां मुंडासुरवदोत्साहदेवदन्तुविघोषिता जीर्वः मुंडासुरभायुक्तबडहाडन्तदैत्यका जीर्वः मुंडासुरशिरोगृह्यखड्गपादनिकर्न्दनीर्वः मुंडासुरशिरोगृह्य हस्तकन्दुकर्णोत्सुका जीर्वः मुंडासुरशिरोहस्तसन्दुष्टज्वरसैनिका जीर्वः मुंडासुरहतप्राप्तदैत्यजङ्गप्रोशिन्नीर्वः ओम मुंडासुरशिरोहस्तविभ्रामितगम्बरा जीर्वः मुंडासुरशिरोहस्तदैत्यजङ्गवीडिता जीर्वः मुंडासुरशिरस्राव रक्तवस्त्रसमुज्ज्वला जीर्वः मुंडमुण्डसुसन्तृष्टदैत्यसैन्यबलागिता जीर्वः ओम मुंडमालालसित्कण्ठलम्बा जिह्वासुनर्दन्नीर्वः मुंडवस्त्रपरिधानसुशोभितशरीरन्नीर्वः ओम मुंडदैत्यवदोत्साह मुनिशङ्कसमुत्सुका जीर्वः ओम मुंडदैत्यवदोत्साह मुनिशङ्कसमुत्सुका जीर्वः मुंडदैत्यवदोत्साह देवसंस्थवैभवा जीर्वः मुंडदैत्यशरच्चेतन्नीर्वः मुंडिन्नीर्वः मुंडरूपिण्नीर्वः मुंडीर्वः मुंडपदन्नीर्वः मुंडोज्ज्वलसुशोभिता जीर्वः मुंडासुरवधोद्भवन्नदेवऋषिगणदोषिता जीर्वडमरुत्कटसन्नद्धा जीर्वडागिनीगणसेविता जीर्वः ओम डमरवङ्कुशहस्ताट्या जीर्वः ओम डाघिनीगणपूजिता जीर्वः ओम डम्बरयुक्तजनोत्साहा जीर्वः ओम डम्बरयुक्तविगर्हिता जीर्वः ओम डाडिमी कुसुमशङ्कासा जीर्वः डाडिमी बलसुप्रिया जीर्वः ओम डकारशोभितवनवेर्वः ओम डम्बिका जीर्वः ओम डाबरोत्सुका जीर्वः ओम डाबर जीर्वः
ఓం డంబరహితా జీర్వః ఓం డంబాడంబసుమత్సుగా జీర్వః డబరూపత్యుసం ప్రీతీర్వా డబరుహస్తసుఖీ జరా జీర్వః ఓం డబరోత్కటసన్నాహతా జీర్వః డబరధ్వని శంకురా జీర్వః ఓం డబరధ్వని సంస్తంభిత దైత్యసంగ విరాజితా జీర్వాం డకారవరసన్మంత్రాయిర్వటకార పరమార్థతా జీర్వః ఓం డకారమంత్ర సర్వస్వాయిర్వటకార హత గిల్బిషా జీర్వః డకార హత దైత్యౌకా జీర్వః డకారగిరి సుప్రియా జీర్వః టకారాక్ష సుప్రీతా జీర్వః టకారామోదాజిండీర్వః డంబాసురసుసంహంతర్నీర్వః డంబాడంబ వివర్జితా జీర్వః టకారహత పాభూకా జీర్వః టకారహత సౌఖ్యతా టకారహత పాభూకా ఇర్వ టకారపర సౌఖ్యతా జీర్వః టకార పూజన ప్రీతా ఇర్వ టకారోజ్వల మధ్యకా జీర్వః ఓం ఏయింకారాక్ష సంపూజ్యార్వ ఏయింకారాక్ష శోభితార్వ ఏయింకారాక్ష శోభిత వనసేర్వః ఓం ఏయింకారధరు వాసిండీర్వ ఏయింకారగిరి సంభవా జీర్వ ఏయింకార గుహ సంస్థితా జీర్వః ఏయింకార సింహ సంవాహ జీర్వః ఏయింకారాక్ష సుస్థిరా జీర్వః ఏయింకారాక్ష సుప్రీతా జీర్వ ఏయింకారవన మధ్యకా జీర్వ ఏయింకారవన మధ్యస్థా జీర్వః ఏయింకారాక్ష సుప్రియా జీర్వ ఏయింకారలసన్ మంత్రాయిర్వ ఏయింకారాక్షర భాసురా జీర్వః ఏయింకారగజ సంరూఢా ఇర్వ ఏయింకార దురకోజ్వరా ఇర్వ ఏయింకార లసద్యోకా జీర్వః ఏయింకార ఆహ్లాదకారుండీర్వ ఏయింకార సంరూఢా ఇర్వ ఏయింకార సుఖ సుప్తికా జీర్వః ఓం ఏయింకారాక్ష రూపిణీర్వ ఏయింకార పరమానందా ఇర్వ ఏయింకార పరమాక్షరా జీర్వః ఏయింకారానంద హృదయా జీర్వ ఏయింకార పరసౌఖ్యతా జీర్వ ఏయింకార యోగ సంశుద్ధా ఇర్వ ఏయింకారా జీర్వః ఏయింకార రూపిణీర్వ ఏయింకార జ్ఞానసంపన్నా జీర్వ ఏయింకార రూపిణీర్వ ఏయింకార సంపదా బుద్ధీర్వః ఏయింకార బలధాజిండీర్వ ఏయింకార జపసౌఖ్యతా ఇర్వ విజ్ఞానజన సంతుష్టా జీర్వః విజ్ఞానజన పూజితా ఇర్వ విజ్ఞానజన సుప్రీతా ఇర్వ విజ్ఞానజన సౌఖ్యతా జీర్వః విజ్ఞాన పరమానందతా జీర్వ విజ్ఞానజన దోషిణీర్వ విజ్ఞానానంద సుఖితా జీర్వః విజ్ఞాన సత్త సందర్శా జీర్వ విజ్ఞానానంద రూపిణీర్వః విజ్ఞానవాద సుప్రీతా జీర్వ విజ్ఞానార్థ వితాంబరా జీర్వ విజ్ఞానవాద మధ్యస్థా జీర్వ విజ్ఞానగణ రూపిణీర్వః విజ్ఞాన జ్ఞాన సంతాత్తన్నీర్వ విజ్ఞాన సుఖధాజిన్నీర్వః విజ్ఞానార్థ వివాత కారణానంద విగ్రహ జీర్వ విజ్ఞాన తత్వ పదార్థ జలసంతేక రాశిన్నీర్వః విజ్ఞాన జ్ఞాన విదితా జీర్వ విజ్ఞానారణ్యవాసిన్నీర్వ విజ్ఞానసవ సుప్రీతా జీర్వ విజ్ఞాన మధుపాజిన్నీర్వః విజ్ఞానామృత సంభాసా జీర్వ విజ్ఞానామృత భాజిన్నీర్వ విజ్ఞానామృతాప్తి మధ్యస్థా జీర్వః ఓం విజ్ఞానాప్తి సమాహ్లాదా జీర్వ విజ్ఞానాప్తి చంద్రమసేర్వః ఓం విజ్ఞానమంధిరా వాసా జీర్వః విజ్ఞాన మధుభృంగికా జీర్వ విజ్ఞానరథ సంభూటా జీర్వః ఓం విజ్ఞాన దుర్గోజ్వలా జీర్వ విజ్ఞాన హృదయానంద సత్స్వరూప ప్రదేశిన్నీర్వః విజ్ఞానానంద సంయోగ ప్రబోధన పటీయశ్చీర్వ విజ్ఞాన మండపాంతస్థ సుపూజిత పదధ్వజా జీర్వః ఓం చేతనా జీర్వ చేతనా రూపా జీర్వః చేతనా రూపధారణీర్వః ఓం చేకారాక్షర సంపూజ్యాయిర్వ చేకారాక్షర మూర్తజా జీర్వ చేకార శోభిత వనపేర్వః ఓం చేకారాక్షర శోభితా జీర్వః చేకార చిత్త నైర్మల్యా జీర్వ చేకారాక్షర సౌఖ్యతా జీర్వః చైకితా శేషభవనా జీర్వః ఓం చేకారానందదాజిండీర్వః ఓం చేరదేశగదా వాసా జీర్వ చేరదేశ సురక్షితా జీర్వః ఓం చేకారాక్షర సంశోభా జీర్వ చేరేశ్వర సురక్షితా జీర్వః ఓం చేకారాంత్య సుశోభితా జీర్వః ఓం చేన సురక్షితా జీర్వ చేతనా చేతనా జీర్వ చేనోజ్వల రూపిణీర్వః చేరచోడాది జయసుస్సర రాజశోర వినాశిన్నీర్వః ఐం హ్రీం క్లీం శోభా జీర్వః చాముండాజీ సుపూజితా జీర్వ విశేష తత్వార్థ జ్ఞానజ్ఞేయ స్వరూపిణీర్వః ఓం పరమానందలహరిజీర్వా ప్రసీదన్న దీపికాజీర్వా స్వయం ప్రకాశకిరణాజీర్వణత్యవైభవశాలిన్నీర్వః విశుద్ధ కేవలాఖండ సత్యకారణాత్మరూపిణీర్వాదిపద్యాంతరహితాజీర్వా మహామాజా విలాసన్నీర్వ గుణత్రయపరిచ్ఛేత్తన్నీర్వః సర్వతత్వప్రకాశికాయిర్వా స్త్రీభుంసభావరసికాజీర్వా జగత్సర్గాదిరంపటాజీర్వః అశేషడామరూపాదిభేదచ్ఛేదన విప్రభాజీర్వణాదివాసనారూపాజీర్వాసనోత్తి ప్రపంచికాయిర్వా ప్రపంచోపసభ ప్రౌఢాజీర్వః సరాచరచకన్మഞ്జీర్వః సమస్త జగదాధారాజీర్వ సర్వసంజీవనోత్సుకాజీర్వ సర్వాకర్షణవశ్యా సర్వకర్మదురంతరాజీర్వ విజ్ఞాన పరమానంద విద్యాజీర్వ సంతాన సిద్ధిదాజీర్వ ఆజురారోగ్య సౌభాగ్య పరశ్రీకీర్తి భాగ్యదాజీర్వ ధన ధాన్య మణివస్త్ర భూషాలేపన బాల్యదాజీర్వ గృహగ్రామ మహారాజ్య సామ్రాశికదాజిన్నీర్వ గాయత్రి ఓనేశాని దుర్గా కాళ్యాదురూపిణీర్వ మత్స్యకూర్మ వరాహాది నానారూప విలాసిన్నీర్వ మహాయోగీశ్వరారాధ్యాజీర్వ శ్రీచక్రస్య పుంజారిణీర్వ ఓం శ్రీ మహాకాళి మహాలక్ష్మి మహాసరస్వతీ స్వరూపిణీ చండికా పరమేశ్వరినీ నమో నమః నానావిధ పరిమళ పత్రపుష్పాణి త్రిశతి నామార్చనం సంపూర్ణం ఓం నమో దేవ్యై మహాదేవ్యై శివాజీ సతతం నమః
नमः प्रकृत्यै भद्रायै नियतां प्रणतास्मताम् अस्य श्रीचण्डीध्वजस्तोत्रमहामन्त्रस्य मार्कण्डेय ऋषियनुष्टुप् श्रीमहालक्ष्मीर्देवता श्रां बीजं श्रीं शक्तिः श्रूं कीलकं भक्तजनस्य वाञ्छितार्थफलसिद्ध्यर्थे जपे विनियोगः श्रावङ्कुष्ठाभ्यां नमः श्रीं दर्शनीभ्यां नमः श्रीमध्यमाभ्यां नमः श्रीवनामिकाभ्यां नमः श्रवणकर्णिकाभ्यां नमः स्रः करदलकरपृष्ठाभ्यां नमः ओं श्रां हृदयाय नमः श्रीं शिरसे स्वाहा श्रूं शिखाजीवषडे श्रैं कवचाय ओं श्रवणनेत्रत्रयाय औषडे स्रहस्त्राजपद्भूर्भुवस्रोमि दिग्बन्ताः ओं श्रीं नमो जगत्प्रतिष्ठाजी देव्यै भूद्यै नमो नमः ओं परमानन्दरूपाजी नित्याजी सततं नमः ओं नमस्तेऽस्तु महादेवी परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा ओं न रक्ष मां शरण्ये देवी धनधान्यप्रदाजिनि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नमस्तेऽस्तु महाकाली परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा ओं नमस्तेऽस्तु महालक्ष्मी परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा ओं नमो महासरस्वती देवी परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा ओं नमो ब्राह्मी नमस्तेऽस्तु परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नमो महेश्वरी देवी परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नमस्तेऽस्तु जगौमारी परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नमस्ते वैष्णवी देवी परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नमस्तेऽस्तु च वाराही परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नारसिंहे नमस्तेऽस्तु परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नमो नमस्ते इन्द्राणी परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नमो नमस्ते चामुण्डे परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नमो नमस्ते नन्दाजी परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा ओं नम रक्तगन्धे नमस्तेऽस्तु परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा ओं शाकम्भरी नमस्तेऽस्तु महादुर्गे परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा ओं शाकम्भरी नमस्तेऽस्तु परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा ओं शिवधूति नमस्तेऽस्तु परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नमस्ते ब्राह्मरी देवी परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नमो नवग्रहरूपे परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नवगौडमहादेवी परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा ओं स्वर्णपूर्णे नमस्तेऽस्तु परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नमो भगवती देवी परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा दिव्ययोगिनी नमस्ते परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नमस्तेऽस्तु महादेवी परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा नमो नमस्ते सावित्री परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा जयलक्ष्मी नमस्तेऽस्तु परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा मोक्षलक्ष्मी नमस्तेऽस्तु परब्रह्मस्वरूपिणि राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा चण्डीध्वजमिदं स्तोत्रं सर्वकामफलप्रदं राजते सर्वजन्तूनां वशीकरणसाधनम् ॐ नमो देव्यै महादेव्यै शिवाजी सततं नमः नमः प्रकृत्यै भद्राजी नियतां प्रणतास्मताम् इन्द्रियाणामधिष्ठात्रिभूतानां चाखिलेश यावदेश तं तस्यै व्याप्तिदेव्यै नमो नमः ॐ नमो भगवती जय जय चामुण्डे चण्डिचण्डेश्वरी चण्डायुधे चण्डरूपधारिणी ताण्डवप्रिये कुण्डलीभूतदिङ्नागमण्डलीभूतकण्ठस्तरे समस्तजगदण्डसंहारकारिणी परे अनन्तानन्तरूपे शिवे नरशिरो मालालङ्कृतवक्षस्थले मणिमुकुटचूडाभत्तार्थचन्द्रकण्ठे महाभीषणे देवी परमेश्वरी महामाजे षोडशकलापरिवृतोल्लासिते महादेवासुरसमरनिहतरुधिरात्रिकृतालम्बिते
धन कमलोद्भासिताकाशे सम्पूर्ण रुद्रशोभितमहाकपालवक्त्रहासिनी दृढधर निबध्यमाण रोमराजीसहित हेम काञ्चीदामोज्ज्वलितवसनारुणी भूतनूपुरप्रज्वलितमहीमण्डले महाशम्भुरूपे महाव्याघ्रशर्माम्भरधरे महासर्पयज्ञोपवीतिनि महाश्मशानभस्मोद्धूलितसर्वाङ्गगात्रे काली काली महाकाली कालाग्निरुद्रकाली कालसङ्गर्षिणी कारणाशिनी कालरात्रिसञ्चारिणी नभोपक्षिणी नानाभूतप्रेतपिशाचगणसहस्रसञ्चारिणी नानाव्याधिप्रशमनी सर्वदुःखशमनी सर्वदारिद्र्यनाशिनी दगदगेत्यास्वादितमांसकण्ठे गात्रविक्षेपकलकलाजमानगङ्गाळधारिणी मधुमांसरुधिरावसिक्तविलासिनी सकलसुरासुरगन्धर्वयक्षविद्याधरकिन्नरकिम्पुरुषादिभिस्तोजपाठचरिते सर्वाडन्तकारिणी सर्वमन्त्राधिकारिणी सर्वशक्तिप्रदाने सकललोकभावने सकललोकभयप्रक्षालिनी सकललोकैकजननी ब्रह्माणी माहेश्वरी कौमारी वैष्णवी संघिनी वाराही इंद्राणी चामुण्डा महालक्ष्मीरूपे महाविद्ये महायोगेश्वरी योगिनी चण्डिके महायोगिनी माजे विश्वेशरूपिणी सर्वाभरणभूषिते आधल विदल सुतल रसातल तलातल महातल भाताल भूर्भुवस्वरमन महर्जनस्तपस्सत्याख्य जुलुस भुवनैकराते महाक्रूरे प्रसन्नरूपधारिणी ओं नमो पितामहाय ओं नमो नारायणाय ओं नमः शिवाय सकललोकजभ्यवान ब्रह्म विष्णुमहेश्वररूपिणी दण्डकमण्डलकुण्डलधारिणी सावित्री सर्वमङ्गलप्रदे सरस्वती भत्मालये पार्वती सकलजगत्स्वरूपिणी शङ्खचक्रगदावत्पदारिणी सरशूल परशुशूलपिनाकटङ्कधारिणी सरचापशूलकरवालकट्कटपरुकाङ्कुशकदापरिशुधोमरडिण्डिपालपुशुण्डी हरिद्रा मुद्गरमुसलभरिकायुधोर्धण्डसकस्रे चन्द्रार्कवन्यनगरे सुन्धरी इन्द्राग्नियमनुरुतिवरुडबाजु सोमेशाडपदारशक्तिहेतुभूते सप्तद्वीपसमुद्रोपरि महाव्याप्तेश्वरीं महासचराचरप्रपञ्चमालालङ्कृतमेथिरीनाथे महाप्रभावे महाकैलासपर्वतोद्यानवरविहारिणी नदीतीर्थदेवता यतनालङ्कृते वसिष्ठवामदेवादिमहामुनिगणवन्द्यमानचरणारविन्दे द्विषद्वारिंशद्वर्णमाहात्म्ये पर्याप्तवेदवेदाङ्गात्यनेकशास्त्रादाधारभूते शब्दब्रह्ममयी लिपि देवी मातृका देवी चिरं मां रक्ष रक्ष मम शत्रून् हूङ्कारेण नाशके नाशके भूतप्रेतपिशाचाधीनुच्चाटजोच्चाटज समस्तग्रहान् वशीकुरु मोहय मोहय स्तम्भय स्तम्भज मोदय मातय मोदय मोदय उन्मादयोन्मादज विध्वंसय विध्वंसय द्रावय द्रावय श्रावय श्रावय स्तोभय स्तोभय शङ्कराभय शङ्कराभज सकलाराधीन मूर्तिनि स्फोटय स्फोटय मम शत्रून् शीघ्रं मार्ज मार्ग जाग्रत् स्वप्नसुषुप्त्यवस्थासु अस्मान् राजशौराग्निजलपातविषभूतय शत्रुमृत्युज्वरादिनानारोगेभ्यो नानाविषारेभ्यो नानाभवादेभ्यः पारकर्ममन्त्रतन्त्रयन्त्रौषधशल्यशून्यक्षत्रेभ्यः संयं मां रक्ष रक्ष ओं श्रीं ह्रीं क्ष्मौं मम सर्वशत्रुप्राणसंहारकारिणी हुं फट् स्वाहा ओं श्रीं ह्रीं क्ष्मौं मम सर्वशत्रुप्राणसंहारकारिणी हुं फट् स्वाहा ओं श्रीं ह्रीं क्ष्मौं मम सर्वशत्रुप्राणसंहारकारिणी हुं फट् स्वाहा ओं उत्ततौ मधुकैटभूमगिषासुरन्दुरिहद्यतौ धूम्रलोचन चण्डमुण्डरक्तबीजमुखांशदाढ दुष्टशुम्भणि शुम्भमर्धिनि रन्धितामरवन्दिते विष्टभद्रजय तुष्टिकारिणि भद्रकाळि नमोऽस्तु ते मंगलचंडिका परमेश्वरयै नमो नमः समस्तोपचारान् समर्पयामि धूपदीपनिवेद्यातिनाराध्य ओम
मङ्गलचण्डिकावरमेश्वरजीरमहादोमाङ्करापजामि साज्यं दुर्वर्ति संयुक्तं मण्डिना योजितं मजाग्रहाणमङ्गलं देवं त्रयोदशविरापणे मङ्गलचण्डिकावरमेश्वरजीरमो नमः ज्ञानप्रदोजिभूतिन्द्रसजामि अनन्तरमाधवनिं समर्पयामि नैवेद्यं प्रोक्षवरुषस्य भूर्भुवस्सुवः मङ्गलचण्डिकावरमेश्वरजीरमचित्रान्नं नारिकेलगन्धपूजकर्तृफलं बहुदीपवर्तन्दते भजामि अनन्तरमाधवनिं समर्पयामि भूर्भुवस्सुवः कोकीवरसमादित्वं नागवलेकरेदं कर्पूरदूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यतां कर्पूरताम्बूलं वेदयामि अनन्तरमाधवनिं समर्पयामि समस्तोपचारान् समर्पयामि कर्पूरज्योतिः ओम नमो देव्यै महादेव्यै शिवाजी सततं नमः नमः प्रकृतियै वज्रायै निगतां प्रणताः स्वताम् ओम महादेव्यै उत्तमे सर्वसिद्ध्यै च दीर्घे तन्नश्चण्डी प्रचोदयात् सर्वस्याब्जै सर्वस्यदित्यै सर्वमेव तेनाप्नोति सर्वं जगति चण्डिकापरमेश्वरी नमो नमः कर्पूरनीराजनं दर्शयामि अनन्तरम् आचमनीयं समर्पयामि दिव्यरक्षां धारयामि ओं हर Please take the Panchamuga Karpura Arati. ओं पुष्पमग्निर्वाजुरसौ वै तपन् चन्द्रमा नक्षत्राणि वर्धन्यः संवत्सरः यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरेनस्य यः परस्य महेश्वरः मङ्गलचण्डिकापरमेश्वरी नमो नमः वेदोक्तं द्रुपाञ्जलिं समर्पयामि छत्रसाम्रादि समस्तोपचारान् समर्पयामि अनजा पूजया मङ्गलचण्डिकापरमेश्वरी प्रीयताम् ओं लभन्तेह पुत्रान् लभन्तेह पौत्रान् सर्वस्याब्ध्यै सर्वसिद्ध्यै सर्वमेव तेनाप्नोति सर्वं जगति हृद्यास्महं जैरणमसोपसद्यामित्रं देवं मित्रतेजन्नोस्तनूरातान् हविषा वर्तयन्तः सतं जीवमितरदस्सवीराः शतमानं भवति सदाजुपुरुषः सतेन्द्रिज आयुष्येभेन्द्रिजे प्रतिष्ठति श्रीर्वत्सस्वमायुष्यमारोहग्यमापीता शोभमानं महीयतेः धान्यं धनं वसुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः मङ्गलचण्डिकापरमेश्वरी प्रसादफलसिद्धिरस्तु Please take the Chandika Devi Prasada. So, we successfully completed the Navaratri 2025 special day 9 Goddess Chandika Parameshwari Tirusati Puja. We specially thanks our registered devotees who participated this event and made more auspicious. Thanks for choosing us. Thanks for watching. Thanks for your participation.